पुराणों में ऐसे लक्ष्मी स्तोत्र बहुत ही कम हैं और कोई भी विद्वान जल्दी ऐसे स्तोत्र नहीं बताता। यह चैनल ही आपका मित्र है, इसीलिए आपके सामने यह गुप्त स्तोत्र प्रस्तुत किया गया है। यह स्तोत्र सर्वमंगलदायक है, शोक और संताप को नाश करने वाला है। यह हर्ष और आनंद प्रदान करता है और धर्म, मोक्ष तथा परम सुख का सखा बन जाता है। नमो भगवते वासुदेवाय। इस स्तोत्र की फलश्रुति में वर्णन है, जो मनुष्य प्रतिदिन प्रातः काल उठकर इसका पाठ करता है वह सब कुछ प्राप्त करता है। जिसके पास पत्नी नहीं है उसे विनम्र, सती, सुशील, सुंदर, रमणीय और प्रियवाणी पत्नी मिलती है। उसे पुत्र पौत्रों वाली शुद्ध, कुलीन, कोमल और श्रेष्ठ संतान प्राप्त होती है। जो पुत्रहीन है उसे दीर्घायु वैष्णव पुत्र प्राप्त होता है। वह पुत्र विद्या, यश और परम ऐश्वर्य से संपन्न होता है। जिसका राज्य नष्ट हो गया हो वह पुनः राज्य प्राप्त करता है और जिसकी श्री अर्थात लक्ष्मी चली गई हो वह पुनः लक्ष्मी प्राप्त करता है। जिसके बंधु नष्ट हो गए हो उसे बंधु मिलते हैं। जिसने धन खोया हो उसे धन प्राप्त होता है। जिसकी कीर्ति नष्ट हो गई हो उसे यश और प्रतिष्ठा दोनों मिलते हैं। ऐसे गुप्त और रहस्यमय स्तोत्र हम आपके लिए लेकर आते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य कीजिएगा, वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में जय मां लक्ष्मी कमेंट करना न भूलें। ऐसे दिव्य स्तोत्र अपने संबंधी जनों से शेयर अवश्य करें। आइए सुनते हैं देवताकृतम श्री लक्ष्मी स्तोत्रम। ओम अथ देवताकृतम श्री लक्ष्मी स्तोत्रम। देवाऊचुः क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दा वृन्दावने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चंपकवने शतशृंगे च सुंदरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्ब काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वे मुनयो मनवस्तथा रुरुदुर्नम्रवदनः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम् अभार्यो लभते भार्यां विनीतां च सुतां सतीम् सुशीलां सुन्दरीं रम्यां मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वद्धर्ममोक्षसुहृत्प्रदम्। देवाऊचुः क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादि परिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दा वृन्दावने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने। कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्ब काननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवताः सर्वे मुनयो मनवस्तथा। रुरुदुर्नम्रवदनः शुष्ककण्ठोष्ठतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीम्। सुशीलां सुन्दरीं रम्यां मतिसुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनम्। परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम्। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियम्। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनम्। हर्षानन्दकरं शश्वद्धर्ममोक्षसुहृत्प्रदम्। देवाऊचुः क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे। शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते। त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी। रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रासे रासेश्वरी त्वं च वृन्दा वृन्दावने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने। कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्ब काननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वा देवताः सर्वे मुनयो मनवस्तथा। रुरुदुर्नम्रवदनः शुष्ककण्ठोष्ठतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीम्। सुशीलां सुन्दरीं रम्यां मतिसुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनम्। परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम्। भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियम्। हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वद्धर्ममोक्षसुहृत्प्रदम्। देवाऊचुः क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दा वृन्दावने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्ब काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वे मुनयो मनवस्तथा रुरुदुर्नम्रवदनः शुष्ककण्ठोष्ठतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं सुशीलां सुन्दरीं रम्यां मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलाम्बराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वद्धर्ममोक्षसुहृत्प्रदम्। देवाऊचुः क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कलः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च वृन्दा वृन्दावने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्ब काननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वे मुनयो मनवस्तथा रुरुदुर्नम्रवदनः शुष्ककण्ठोष्ठतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद्ध्रुवम्। अभार्यो लभते भार्यां विनीतां च सुतां सतीं सुशीलां सुन्दरीं रम्यां मतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद्ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वद्धर्ममोक्षसुहृत्प्रदम्। ॐ श्रीब्रह्मवैवर्वतपुराणे श्रीकृष्णजन्मखण्डे उत्तरे 56 अध्यायान्तर्गतं श्रीलक्ष्मीस्तोत्रम्।